श्री गणेशाय नमः। अथ श्री कात्यायनी स्तोत्रम्। या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां काम्बीजजपसंस्तुतां काङ्कारहर्षिणी कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी। ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा
परम शक्ति परम भक्ति कात्यायन सुते नमोस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायन सुते नमोस्तुते। काम्बीजां कामजपानन्दा काम्बीज जपतोषिता काम्बीज जपाशक्तां काम्बीज जप संस्तुतां कांकार हर्षिणी कां धनदां धनमानसां काम्बीज जपकारिणीं काम्बीज तपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी। ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी। वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परम भक्ति कात्यायनसुते नमोस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोस्तुते। काम्बीजां कामजपानन्दा काम्बीज जपतोषिता काम्बीज जपाशक्तां काम्बीज जप संस्तुतां कांकार हर्षिणी कां धनदां धनमानसां काम्बीज जपकारिणीं काम्बीज तपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी। ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी। वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां
षष्ठदुर्गां त्रिनेत्रां वराभीतकरां शगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां काम्बीजजपसंस्तुतां काङ्कारहर्षिणी कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां शगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां काम्बीजजपसंस्तुतां काङ्कारहर्षिणी कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां
काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां काम्बीजजपसंस्तुतां काङ्कारहर्षिणी कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते
पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां काम्बीजजपसंस्तुतां काङ्कारहर्षिणी कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी। ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी। वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां काम्बीजजपसंस्तुतां काङ्कारहर्षिणी कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी। ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी।
वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां काम्बीजजपसंस्तुतां काङ्कारहर्षिणी कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कामकीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। काम्बीजां कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां काम्बीजजपसंस्तुतां
काङ्कारहर्षिणी कां कां धनदां धनमानसां कां बीजजपकारिणीं कां बीजतपमानसां कां कारिणीं कां सूत्रपूजितां कां बीजधारिणीं कां कीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी या देवी सर्वभूतेषु कात्यायनी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च शुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्विनीं स्वर्णवर्णाम् आज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलिविभूषितनिम्ननाभिं काञ्चनाभां वराभय पद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचित्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते कां बीजां कां जपानन्दा कां बीजजपतोषिता कां बीजजपाशक्तां कां बीजजपसंस्तुतां काङ्कारहर्षिणी कां कां धनदां धनमानसां कां बीजजपकारिणीं कां बीजतपमानसां कां कारिणीं कां सूत्रपूजितां कां बीजधारिणीं कां कीं कूं कैं कौं कः ठः छः स्वाहा रूपिणी कात्यायनी मुखं पातु कां कां स्वाहा स्वरूपिणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी।